आरे बादशदचुनां स्वाहा इदमग्ने पवमानाय इदं न मम ॐ भूर्भुवस्वः अग्निऋषि पवमान पाञ्चजन्य पुरोहित तमीमहे महागयम् इदमग्नये पवमानाय इदं न मम ॐ भूर्भुवस्वः अग्ने पवस्तु सपा अस्मे वर्चस्तु वीर्यं ददद्रैमयि भोजं स्वाहा इदमग्नये पवमानाय इदं न मम ॐ भूर्भुवस्वः प्रजापतेन त्वदेता नन्यो विश्वा जातानि परिता बभूव यत्कामास्ते जुहुमस्तन्तु अस्तु वयं श्यामपतयोरयिणाम् इदं प्रजापतये इदं न मम ॐ तन्नो अग्ने वर्णस्य विद्वान् देवस्य हेडो प्रजाशिष्टाः यजिष्णो वहितमशोषिचानो विश्वादेशांसि स्वाहा ॐ भूर्भुवस्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ आदित्यवर्णे तपसोऽधिजातु वनस्पतिस्तव वृक्षोद बिल्वः तस्य फलानि तपसा नुदन्तु मा यान्तारयाश्च भाग्यलक्ष्मी ॐ भूर्भुवस्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ उपैतु मां देवसखा कीर्तिश्च मणिना सह प्रार्दुतोऽसि राष्ट्रेऽस्मिन् कीर्तिं वृद्धिं ददातु मे ॐ भूर्भुवस्वः भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ स्तुतिपासा मला ज्येष्ठा अलस्मिन्याशयाम्यहम् अभूतिं न समुद्धिं च सर्वा निर्वृतमे गृहात् ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां तामि उपवय श्रियम् ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ मनसः काममाकूतिं वाचः सत्यमशीमहि पशूनां रूपमन्यश्च मैश्रीशयतां यशः ॐ भूर्भुवस्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ खड्गमेना प्रजा भूता मयि संभ्रम खड्गम श्रियं वासय मे कुले मातरं पद्ममालिनीम् ॐ भूर्भुवस्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ आपसुजन्तु स्थिग्धानि चिक्लितवसमे गृहे निच देवीं मातरं श्रियं वासय मे कुले ॐ भूर्भुवस्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ मर्दां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ॐ भूर्भुवस्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ मर्दां यक्कर्णीं यष्टिं पिङ्गळां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह ॐ भूर्भुवस्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ तामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो यास्योऽस्मान् विन्देय पुरुषानहम् ॐ भूर्भुवस्वः तस्य वितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ यः शुचिप्रयतो भूत्वा यदाज्यमन्वहं श्रियं पञ्चदशचरं च श्रीकामदृतं जपेत् इदं लक्ष्म्ये इदं न मम ॐ भूर्भुवस्वः तस्य वितुर्वरेण्यं भर्गो देवस्य